सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कस्मिंश्चित् ग्रामे कश्चन सत्पुरुषः आसीत्। सः भिक्षाटनं कृत्वा जीवनं यापयति स्म। सः प्रतिदिनं तपः करोति स्म। अतः तस्य मनः निर्मलं शान्तं च आसीत्। तपसः कारणतः सः अन्येषां मनसः भावनां ज्ञातुं शक्नोति स्म। एकदा सत्पुरुषेण कश्चन प्रवासः कृतः। मध्ये मार्गं सः श्रान्तः, पिपासितः अपि अभवत्। सः समीपे एकं कुटीरं पश्यति, तत्र गच्छति च। सत्पुरुषः कुटीरस्वामिनं जलं याचते। स्वामी जलं ददाति, किन्तु तेन दत्तं जलं पीत्वा सत्पुरुषः प्रसन्नः न अभवत्। सः ततः शीघ्रं प्रस्थातुम् इष्टवान्। तदा स्वामी उक्तवान्, किञ्चित् क्षीरं पीत्वा गच्छतु भवान् इति। सत्पुरुषः उक्तवान्, धन्यवादः, अहं क्षुधितः नास्मि, अतः गन्तुम् अनुमतिं ददातु इति। कृपया क्षणम् उपविशतु, दुग्धम् आनयामि, मम आतिथ्यं स्वीकृत्य एव गच्छतु इति उक्त्वा स्वामी अन्तः गत्वा चषकेण क्षीरम् आनीय सत्पुरुषाय दत्तवान्। क्षीरं पातुं सत्पुरुषस्य मनः न अङ्गीकरोति। तस्य मनसः किञ्चिदिव अस्वस्थता भवति। सः क्षीरस्य चषकं न स्पृशति। स्वामी पुनः पुनः अनुरोधं कृतवान्। स्वामिनः अनुरोधकारणतः सत्पुरुषः अनिवार्यतया क्षीरं पातुं चषकं गृहीतवान्। चषकतः चमसपरिमितमेव क्षीरं हस्ते स्वीकृत्य पीतवान्। क्षीरपानस्य अनुक्षणं सत्पुरुषः स्वामिनं पृच्छति, कुटीरस्य पार्श्वे भवतः धेनुः अस्ति किम् इति। आम् उत्तरं ददाति स्वामी। कृपया मह्यं तां दर्शयति वा? सत्पुरुषः निवेदनं कृतवान्। स्वामी तत् अङ्गीकृत्य सत्पुरुषं कुटीरस्य पार्श्वस्थं गोष्ठं नीतवान्। तत्र बद्धां धेनुं दर्शितवान् च। सत्पुरुषः धेनुं, तस्याः कण्ठे स्थितां रज्जुं, धेन्वाः बहिः गमनमार्गं चापि पश्यति। पुनः पुनः तानेव अवलोकते। तस्य मनः विचलितं भवति। तदा स्वामी पृष्टवान्, किं जातं, किं चिन्तयति भवान् इति। सत्पुरुषः उक्तवान्, किमपि न इति। स्वामी पुनः पृष्टवान्, भवान् चिन्तामग्नः इव दृश्यते। चिन्तायाः कारणं किं, वदतु भवान् इति। सत्पुरुषः, यदि ज्ञातुमिच्छति तर्हि सत्यं वदामि इति उक्तवान्। स्वामी उक्तवान्, वदतु, अवश्यं वदतु, निस्सङ्कोचं वदतु इति। सत्पुरुषेण उक्तं, क्षन्तव्यः अहम्, एषा धेनुः भवतः न। तत् श्रुत्वा कुपितः स्वामी पृष्टवान्, किं वदति भवान् इति। सत्पुरुषः दृढस्वरेण उक्तवान्, कोपं मा करोतु। निश्चयेन एषा धेनुः भवदीया न। एषा भवता कुतश्चित् चोरिता अस्ति। नास्ति तत्र कोऽपि सन्देहः इति। यद्यपि स्वामी कुपितः भवति, तथापि तस्य मुखे निस्तेजस्कता दृश्यते। तस्य स्वरः कम्पमानः भवति। दृष्टिः चञ्चला जायते। सत्पुरुषः तीक्ष्णया दृष्ट्या स्वामिनः नेत्रे दृष्टवान्। अधोमुखसंजातः स्वामी उक्तवान्, सत्यम्, एषा धेनुः मया चोरिता अस्ति। ततश्च सः पृष्टवान्, हे साधु, एतां वस्तुस्थितिं
भवान् कथं ज्ञातवान् इति। सत्पुरुषः उक्तवान्, भवता दत्तं क्षीरं यदा मया चमसपरिमितमेव पीतम् अनुक्षणं मम मनसि किञ्चित् आन्दोलनम् आरब्धम्। भवतः धेनुः चोरयितव्या इति। तेन उद्देशेन प्रभावितः अहं धेनुं द्रष्टुम् इष्टवान्। तेनैव उद्देशेन मया धेनुः, तस्याः बन्धनरज्जुः, गोष्ठतः गमनमार्गः च सूक्ष्मतया द्रष्टाः। यावत् चौर्यवाञ्छा प्रबला भवेत् तावता एव इतः गन्तुम् इच्छामि, अनुमतिं ददातु इति। गच्छतु गच्छतु भवान्। तथापि अन्ते एकः प्रश्नः, एषा चोरिता धेनुः इति कथं ज्ञातं भवता इति स्वामी अपृच्छत्। ईश्वरस्य कृपा। यदा अन्नं स्वीकरोमि तदा एव मनसि विशिष्टाः तरङ्गाः उद्भवन्ति। तैः तरङ्गैः अन्नदातुः वृत्तिं जानामि। अन्नदातुः वृत्तिः अन्नम् आरूढा भवति इति अवदत् सत्पुरुषः। स्वामी पश्चात्तापम् अनुभूय सत्पुरुषं वन्दित्वा उक्तवान्, मया पापम् आचरितं। चोरितां धेनुम् अद्य एव प्रतिदास्यामि तस्याः स्वामिने इति।